श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे नवोत्तरशततमः सर्गः। रावणस्य ध्वजभङ्गः। ततः प्रवृत्तं सुक्रूरं रावणयोस्तदा सुमहद्वैरथं युद्धं सर्वलोकभयावहम्। ततो राक्षससैन्यञ्च हरीणाञ्च महद्बलं प्रगृहीतप्रहरणं निश्चेष्टं समतिष्ठता। सम्प्रयुद्धौ ततो दृष्ट्वा बलवन्नरराक्षसौ व्याक्षिप्तहृदयाः सर्वे परं विस्मयमागताः। नानाप्रहरणैर्व्यग्रैः भुजैर्विस्मितबुद्धयः सर्पन्तं प्रेक्ष्य सङ्ग्रामं नाभिजग्मुः परस्परम्। रक्षसां रावणं चापि वानराणां च राघवं पश्यतां विस्मिताक्षाणां सैन्यं चित्रमिवाबभौ। तौ तु तत्र निमित्तानि दृष्ट्वा रावणराघवौ कृतबुद्धिस्थिरामर्षौ युयुधाते ह्यभीतवत्। जेतव्यमिति काकुत्स्थः मर्तव्यमिति रावणः धृतौ स्ववीर्यसर्वस्वं युद्धे दर्शयतां तदा। ततः क्रोधाद्दशग्रीवः शरान् सन्धाय वीर्यवान् मुमोच ध्वजमुद्दिश्य राघवस्य रथे स्थितम्। ते शरास्तम् अनासाद्य पुरन्दररथध्वजम् रथशक्तिं परामृश्य निपेतुर्धरणीतले। ततो रामोऽपि संक्रुद्धः चापम् अयम्य वीर्यवान् कृतप्रतिकृतं कर्तुं मनसा सम्प्रचक्रमे। रावणध्वजमुद्दिश्य मुमोच निशितं शरं महासर्पमिवासह्यं ज्वलन्तं स्वेन तेजसा। जगामसमहीं छित्त्वा दशग्रीवध्वजं शरः स निकृत्तोपतद्भूमौ रावणस्य रथध्वजः। ध्वजस्योन्मथनं दृष्ट्वा रावणः सुमहाबलः सम्प्रदीप्तोऽभवत् क्रोधात् अमर्षात् प्रदहन्निव। सरोषवशमापन्नः शरवर्षं महद्वमन् रामस्य तुरगान् दीप्तैः शरैः विव्याध रावणः। ते विद्धा हरयः तत्र नास्खलन्नापि बभ्रमुः बभूवुः स्वस्थहृदयाः पद्मनाळैरिवाहताः। तेषाम् असम्भ्रमं दृष्ट्वा वाजिनां रावणस्तदा भूय एव सुसंक्रुद्धः शरवर्षं मुमोचः। गदाश्च परिघाश्चैव चक्राणि मुसलानि च गिरिशृङ्गाणि वृक्षांश्च तथा शूलपरश्वथान्। मायाविहितमेतत्तु शरवर्षम् अपातयत् तुमुलं त्रासजननं भीमं भीमप्रतिस्वनम्। तद्वर्षम् अभवद्युद्धे नैकशस्त्रमयं महत् विमुच्य राघवरथं
समन्ताद्वानरे बले सायकैरन्तरिक्षं च चकाराशु निरन्तरं सहस्रशस्ततो बाणान् अश्रान्तहृदयोद्यमः मुमोच च दशग्रीवः निस्सङ्गेनान्तरात्मना व्यायच्छमानं तं दृष्ट्वा सत्वरं रावणं रणे प्रहसन्निव काकुत्स्थः सन्दधे सायकान् सितान् स मुमोच ततो बाणान् रणे शतसहस्रशः तान् दृष्ट्वा रावणश्चक्रे स्वशरैः खं निरन्तरम् ततस्ताभ्यां प्रमुक्तेन शरवर्षेण भास्वता शरबद्धमिवाभाति द्वितीयं भास्वदम्बरम् नानिमित्तो भवद्बाणः नातिभेत्ता न निष्फलः अन्योन्यम् अभिसंहत्य निपेतुर्धरणीतले तथा विसृजतो बाणान् रामरावणयोर्मृधे प्रायुध्यताम् अविच्छिन्नम् अस्यन्तौ सव्यदक्षिणम् चक्रतुश्च शरौघैस्तौ निरुच्छ्वासमिवाम्बरम् रावणस्य हयान् रामः हयान् रामस्य रावणः जघ्नतुस्तौ तथान्योन्यं कृतानुकृतकारिणौ एवं तौ तु सुसंक्रुद्धौ चक्रतुर्युद्धमद्भुतं मुहूर्तम् अभवद्युद्धं तुमुलं रोमहर्षणम् प्रयुध्यमानौ समरे महाबलौ सितैः शरैः रावणलक्ष्मणाग्रजौ ध्वजावपातेन स राक्षसाधिपः भृशं प्रचुक्रोध तदा रघूत्तमे इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 9-शततमः सर्गः।